पद्माख्यपितवाससं कृष्णकदमालिनं ध्यायति नासदुर्गतिः वटुस्थितो ब्रह्मावटोऽध्यं केशवं वटो विष्णोः वटो धारयते विग्रह यमारम्भकरवायं सवायं समं भवतु। मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वजं मङ्गलं पुण्डरीकाक्षं मङ्गलं मधुसूदनं माधव माधव विष्णु माधव माधव रीश्वरं ते साधवा नित्ये सकलकार्येषु माधवायमारम्भकर्मायं शुभायं शुभं भवतु। ॐ विष्णुगङ्गाद्याः सर्वत्रागसः गङ्गेश्वर जमनेश्चैव गोदावरीशं नर्मदे सिन्धु कावेरी जलसमसनदे कुरु कुरु कुत्र गङ्गा प्रवाह संस्कृते एतानि पुण्यथानि मम यजमानस्य नागस्य गोत्रस्य मनोजकुमारदासस्य तस्य पितृपितामह प्रपितामहिनं बापाଙ୍କ ଭଲ ନାଁଟା तस्य पितृः आनन्दचरणदासस्य तस्य पितृपितामह ବୁଢ଼ା ନା ଯୁଗଳ तस्य पितृपितामह जुगलदासस्य तस्य पितृपितामह प्रपितामह ତାଙ୍କ चौधरी दासस्य सांवत्सरिक विहितस्रासमये संकल्पकाले हन्ता विष्णु शुक्लाम्बरधर विष्णु शशिवर्णं चतुर्भुजनं प्रसन्नवदन ध्यायो सर्वविग्रह प्रसन्दे शुद्ध सकल कल्याणं मार्जनं चतुरायते पुरुषतमं च पितरामि सनोरि शङ्कचक्रदा प्रणजकलजकुण्डपटिका संरक्षणं शरणागतं विष्णु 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 अद्य हवनं विशिष्ट भूप्रदेशे भूप्रदेशे अद्य कार्तिकमासे शुभ शुक्लपक्षे अद्य शुभनाम धैर्यकेन्द्रेश्वरस्थितं तथा स्थानवस्थिते हरिग्रहयोगलग्नकरणमुहूर्तकांशकेषु प्रभक्तविधि विष्णुविशिष्टायं मम यजमानस्य नागस्य गोत्रस्य मनोजकुमारदासस्य तस्य पितृः आनन्दचरणदासस्य तस्य पितृपितामह जुगलदासस्य तस्य पितृपितामह पितामह चौधरीदासस्य संवत्सरवितस्रासमकाले वहन्तः कालसं विश्वदेवाः कामसं विश्वदेवात्रागसं पितृपितामह महितृपितामह माबाहयं स्थापयं पिण्डो प्रियासनं नमः रुद्राय नमः ब्रह्मणे नमः विष्णवे नमः पिण्डो पिण्डस्थानं संस्कारं कुर्यातः पिण्डो प्रियासनं नमः पिण्डोपरि पादे पादासनं नमः सन्नोदप्रविष्टाय आपवन् संजुरो विस्रवन्तो नः पिण्ड संस्कारं कुर्यातं सन्नोचपद ॐ हरि ओं जेता ओं जेता सुरकुलपीतोरुलुक्त पिण्डोदक क्रियाः जेतप्यकृतचूडाश्च चकरभाविनिसृता सन्नेहन क्रियते जगुण्डापरं भुविदादन पिण्डनं गन्धं परमते नागस्य गोत्रस्य मनोजकुमारदासस्य तस्य पितृः आनन्ददासस्य तस्य पितृपितामह प्रपितामह संवत्सरविहितस्रा समये एष विघ्नपिण्डं दिव्यं नमः। ଗୋଟେ ମୁଠା ଏମିତି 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 ନାଇଁ ଏମିତି ହଁ ତାପରେ ଆଣ୍ଠୁ ପଡ଼ିବ ଛାଡ଼ିଦେବେ ତ ଦେଇ ସବୁ ଜାଗା ଦେଇଦେବ ଆଣ୍ଠୁ ପଡ଼ିବ ଏମିତି ବୁଲିବ। ଯେତା ସୁନକଲପୀତୋର ଲୁପ୍ତପିଣ୍ଡୋଦକ କ୍ରିୟାः ଯେ ଚାପ୍ୟ କୃତ ଚୂଡ଼ାଚ ଯଜଗ୍ରହ ବିଂଶନାଗस्य ଗୋत्रस्य मनोज कुमारदासस्य तस्य पितृः आनन्दचरणदासस्य संवत्सरविहितस्रासं एष ପିଣ୍ଡं ସବୁ ଜାଗା ଛାଡ଼ିଦିଅ ସବୁ ଜାଗା ଛାଡ଼ିଦେବ ମାତ୍ର 4 ମୁଠା ବିରା ହଁ ପିଣ୍ଡଟା ହେବା କଥା ଗୋଟେ ମୁଠାରେ ମୁଠା ହବ। ନାଗस्य ଗୋत्रस्य ଯୁଗଳ କୁମାର ଦାସस्य ତଥା ବିହିତಂ ତस्य ପିତୃପିତାମହ ପ୍ରପିତାମହनं ଚୌଧୁରୀ ଦାସस्य ଯଥା ବିଭାଗಂ ପିଣ୍ଡୋପରି ଇ ପିଣ୍ଡୋପରି କ୍ରମକଂ ନମଃ। ଏଗୁଡା ଦ୍ୱିତୀୟ ପିଣ୍ଡ ପିଣ୍ଡୋପରି କ୍ରମକଂ ନମଃ ପିଣ୍ଡୋପରି ପରିଧସ୍ୟ ବାସଃ ଓಂ ପରିଧାସେ ଦଶଦାସେ ଦୀର୍ଘାୟୁ ରଶ୍ମି ସତ୍ୟଜୀବାମି ସରସମୃତାରାୟ ସୁଷମପି ସମ୍ବସ୍ये पिण्डोपरि पिण्डोपरि तथा विभागं पिण्डोपरि तथा विभागं पिण्डोपरि तथा विभागं गन्धर्नमः पकैदिଅ पिण्डोपरि गन्धर्नमः पिण्डोपरि तथा विहितं नमः ପିଣ୍ଡୋପରି ହାତ ଧୋଇଦିଅ ତାର ଭିତରେ ଏଟାକୁ ମୁଣ୍ଡରେ ଟାଣିଦିଅ। କଶ୍ୟପ ତ୍ରାୟ ସଂଦମଦଗ୍ନେ ତ୍ରାୟ ସଂଦମାନ ତ୍ରାୟ ସମ୍ବଲାୟ ବର୍ଚସେ ପିଣ୍ଡୋପରି ଇ अर्घ्योदकं स्वाहा ପାଣି ଟିକେ अर्घ्योदकं स्वाहा पिण्डोपरि दीप पिण्डोपरि दीपः स्वाहा पिण्डोपरि दीपः स्वाहा। ଏଟା ବୁଲେଇ ଦିଅ ପିଣ୍ଡୋପରି ଦୀପ ଧୂପಂ ସ୍ୱାହା। ସମସ୍ତଙ୍କୁ ଡାକ ମୁଣ୍ଡିଆ ମାରିବ। ଶ୍ରୀଚତେ ଲକ୍ଷ୍ମୀଶ୍ଚ ପତ୍ନୀ ମୁଣ୍ଡିଆ ତମେ ତ ପ୍ରଥମ ମୁଣ୍ଡିଆ ମାରିବ। ଶ୍ରୀଚତେ ହେଟା ମତେ ଦିଅ ଆଉ କେତେକ ଜିନିଷ ହେଲେ କଥା କହିବି।